ओम श्री गुरुभ्यो नमः। हरिः ओम। हरिः ओम्. I mean, if अस्य मध्यमचरित्रस्य 3 times अस्य मध्यमचरित्रस्य अस्य मध्यमचरित्रस्य अस्य मध्यमचरित्रस्य विष्णुर्ऋषिः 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 महालक्ष्मीर्देवता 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 उष्णिक्छन्दः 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 शाकम्भरी शक्तिः शाकम्भरी शक्तिः शाकम्भरी शक्तिः शाकम्भरी शक्तिः दुर्गा बीजम् दुर्गा बीजम् दुर्गा बीजम् दुर्गा बीजम् वायुस्तत्त्वम् वायुस्तत्त्वं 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 यजुर्वेदस्वरूपम् यजुर्वेदस्वरूपं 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 महालक्ष्मी प्रीत्यर्थम् अर्थार्थे जपे विनियोगः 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 ध्यानम् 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 अक्षस्त्रक्परशुगदेषु अक्षस्रक्परशुं गदेषु अक्षस्रक्परशुं गदेषु अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुकुण्डिकाम् कुलिशं पद्मं धनुः कुण्डिकां कुलिशं पद्मं धनुः कुण्डिकां कुलिशं पद्मं धनुः कुण्डिकाम् अक्षस्त्रक्परशुं गदेषु कुलिशं पद्मं धनुकुण्डिकाम् अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुः कुण्डिकाम् अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुः कुण्डिकाम् अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुः कुण्डिकाम् दण्डं शक्तिमसिं च चर्मजलजम् दण्डं शक्तिमसिं च चर्मजलजम् दण्डं शक्तिमसिं च चर्मजलजम् दण्डं शक्तिमसिं च चर्मजलजम् घण्टां सुराभाजनम् घण्टां सुराभाजनं घण्टां सुराभाजनं घण्टां सुराभाजनम् अक्षस्त्रक्परशुं गदेषु कुलिशं पद्मं धनुकुण्डिकाम् अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुः कुण्डिकाम् अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुः कुण्डिकाम् अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुः कुण्डिकाम् दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम् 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 शूलं पाशसुदर्शने च ददतीम् शूलं पाशसुदर्शने च दधतीम् शूलं पाशसुदर्शने च दधतीम् शूलं पाशसुदर्शने च दधतीम् हस्तैः प्रवालप्रभाम् हस्तैः प्रवालप्रभाम् हस्तैः प्रवालप्रभाम्
हस्तैः प्रवालप्रभाम् शूलं पाशसुदर्शने च ददतीं हस्तैः प्रवालप्रभाम् शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवालप्रभाम् शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवालप्रभाम् शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवालप्रभाम् देवेशैरिभमर्दिनीम् सेवे सैरिभमर्दिनीं सेवे सैरिभमर्दिनीं सेवे सैरिभमर्दिनीम् इह महालक्ष्मीं सरोजस्थिताम् इह महालक्ष्मीं सरोजस्थिताम् इह महालक्ष्मीं सरोजस्थिताम् इह महालक्ष्मीं सरोजस्थिताम् सेवेशैरिभमर्दिनीम् इह महालक्ष्मीं सरोजस्थिताम् सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् सेवे सैरिभमर्दिनीम् इह महालक्ष्मीं सरोजस्थिताम् सेवे सैरिभमर्दिनीम् इह महालक्ष्मीं सरोजस्थिताम् सेवे सैरिभमर्दिनीम् इह महालक्ष्मीं सरोजस्थिताम् अक्षस्त्रक्परशुं गदेषु कुलिशं पद्मं धनुक्कुण्डिकाम् अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुः कुण्डिकाम् अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुः कुण्डिकाम् अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुः कुण्डिकाम् दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम् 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 शूलं पाशसुदर्शने च ददतीं हस्तैः प्रवालप्रभाम् शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवालप्रभाम् शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवालप्रभाम् शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवालप्रभाम् सेवेशैरिभमर्दिनीम् इह महालक्ष्मीं सरोजस्थिताम् सेवे सैरिभमर्दिनीम् इह महालक्ष्मीं सरोजस्थिताम् सेवे सैरिभमर्दिनीम् इह महालक्ष्मीं सरोजस्थिताम् सेवे सैरिभमर्दिनीम् इह महालक्ष्मीं सरोजस्थिताम् Okay, this is the Dhyana Shloka of Mahalakshmi, who is the Madhyama Charitra's Devata. So if you would have noticed in the first Charitra, Pratama Charitra, we would have started with Om Aim Markandeya Uvacha. Modal Akshara, first Akshara of Navakshari would have been used there. Now, the second Akshara is going to be used here because the Adhishtana Devata for the Madhyama Charitra is Mahalakshmi. So, it goes like this: Om Hreem Rishiruvacha. ॐ ह्रीं ऋषिरुवाच ॐ ह्रीं ऋषिरुवाच ॐ ह्रीं ऋषिरुवाच देवासुरमभूत्युद्धम् देवासुरमभूद्युद्धम् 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 पूर्णमब्दशतं पुरा पूर्णमब्दशतं पुरा पूर्णमब्दशतं पुरा पूर्णमब्दशतं पुरा. Yeah, just like I have said in the other chapters, in every single line, you have to find the place where the line is broken into two and take a breath over there. So the chant will be a little more better. In this case, Devasuramabhut Yuddham, that's the place you got to stop. Devasuramabhut Yuddham Purnamabdashatam Pura. That gives a clean chant.
देवासुरमभूत्युद्धं पूर्णमब्धशतं पुरा. Once more. देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा महिषे सुराणामधिपे महिषे सुराणामधिपे महिषे सुराणामधिपे महिषे सुराणामधिपे देवानां च पुरन्दरे देवानां च पुरन्दरे देवानां च पुरन्दरे देवानां च पुरन्दरे महिषे सुराणामधिपे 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 देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर् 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 देवसैन्यं पराजितं देवसैन्यं पराजितं देवसैन्यं पराजितं देवसैन्यं पराजितं तत्रासुर Go ahead. तत्रासुरैर्महावीर्यैर्देवसे सैन्यं पराजितं तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं सारी गुरुजी जित्वा च सकलान् देवान् जित्वा च सकलान् देवान् जित्वा च सकलान् देवान् जित्वा च सकलान् देवान् इन्द्रो भून्महिषासुरः इन्द्रो भून्महिषासुरः इन्द्रो भून्महिषासुरः इन्द्रो भून्महिषासुरः जित्वा च सकलान् देवान् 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 इन्द्रो भून्महिषासुरः ततः पराजिता देवाः ततः पराजिता देवाः ततः पराजिता देवाः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पद्मयोनिं प्रजापतिं पद्मयोनिं प्रजापतिं पद्मयोनिं प्रजापतिं ततः पराजिता देवाः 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 पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र पुरस्कृत्य गतास्तत्र पुरस्कृत्य गतास्तत्र पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यत्रेष गरुडध्वजौ यत्रेष गरुडध्वजौ यत्रेष गरुडध्वजौ यथा वृत्तं तयोस्तद्वन् यथा वृत्तं तयोस्तद्वन् यथा वृत्तं तयोस्तद्वन् यथा वृत्तं तयोस्तद्वन् महिषासुरचेष्टितं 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 So in this line, the breaking of the line goes till yata vrittam tayostadvan mahishachuracheshtitam. So it will become a clean chant. So every sentence you have to identify that half portion, the 50% portion. In the previous sentence, puraskritya gatastatra yatresha garudadvajau, that was the 50%. Yata vrittam tayostadvan mahishachuracheshtitam. यथा वृत्तं तयोस्तद्वन् महिषासुरचेष्टितं यथा वृत्तं तयोस्तद्वन् महिषासुरचेष्टितं यथा वृत्तं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशाः कथयामासुर् देवाभिभव विस्तरम्
देवाभिभव विस्तरम् देवाभिभव विस्तरम् देवाभिभव विस्तरम् सूर्येन्द्राग् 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 न्यनिलेन्दूनां ज्ञनिलेन्दूनां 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 सूर्येन्द्राग्न्यनिलेन्दूनां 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 This is the place where many people want to swallow the words and they will rush. So this will identify a low quality chant and a good one. Suryendragnyanilendunam. So these are the areas where these difficult portions generally people want to skip, swallow the words, cough and run away. So that is where we have to pay more attention. Suryendragnyanilendunam. सूर्येन्द्राग्न्यनिलेन्दूनां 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 Yamasya varunasya cha. यमस्य वरुणस्य च यमस्य वरुणस्य च यमस्य वरुणस्य च सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारांस अन्येषां चाधिकारांस अन्येषां चाधिकारांस अन्येषां चाधिकारांस स्वयमेवाधितिष्ठति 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 अन्येषां चाधिकारांस स्वयमेवाधितिष्ठति अन्येषां चाधिकारांस स्वयमेवाधितिष्ठति अन्येषां चाधिकारांस स्वयमेवाधितिष्ठति अन्येषां चाधिकारांस स्वयमेवाधितिष्ठति स्वर्गान्निराकृता सर्वे स्वर्गान् निराकृताः सर्वे स्वर्गान् निराकृताः सर्वे स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि तेन देवगणा भुवि तेन देवगणा भुवि तेन देवगणा भुवि स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या विचरन्ति यथा मर्त्या विचरन्ति यथा मर्त्या विचरन्ति यथा मर्त्या महिषेण दुरात्मना महिषेण दुरात्मना महिषेण दुरात्मना महिषेण दुरात्मना विचरन्ति यथा मर्त्या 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 महिषेण दुरात्मना एतद्वः कथितं सर्वम् एतद्वः कथितं सर्वम् एतद्वः कथितं सर्वम् एतद्वः कथितं सर्वम् अमरारिविचेष्टितम् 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 एतद्वः कथितं सर्वम् अमरारिविचेष्टितम् एतद्वः कथितं सर्वम् अमरारिविचेष्टितम् एतद्वः कथितं सर्वम् अमरारिविचेष्टितम् एतद्वः कथितं सर्वम् अमरारिविचेष्टितम् शरणं च प्रपन्नास्मो शरणं च प्रपन्नास्मो शरणं च प्रपन्नास्मो शरणं च प्रपन्नास्मो See, there is a little difference. Sharanam cha prapannas. You have to hold the cha because it is followed by a pra. So again, technically, whatever you're chanting is not
wrong, but no, it will give a little more, you are more flavoring it better so that no, it is presented well. Sharanancha prapannasmo. Sharanam cha. Guruji, actually at that time, Vaha, the yes. instead of cha, it's Yeah. vaha. Seri. Varka. Ama. Okay. Sharanam. Vaha. It is va with visarga. Okay. Sharanam vah prapannasmo. Sharanam vah prapannasmo. Sharanam vah prapannasmo. Sharanam vah prapannasmo. Vadastasya vichintyatam. Vadhastasya vichintyatam. Vadhastasya vichintyatam. Vadhastasya vichintyatam. Ittam nishamya devanam. Ittam nishamya devanam. Ittam nishamya devanam. Ittam nishamya devanam. Vachamsi madhusudanah. Vachamsi madhusudanah. Vachamsi madhusudanah. Vachamsi madhusudanah. Ittam nishamya devanam. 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 Vachamsi madhusudanah. Chakarakopam shambhuscha. Chakarakopam shambhuscha. Chakarakopam shambhuscha. Chakarakopam shambhuscha. Brukuti kutilananau. Bhrukuti kutilanano. Bhrukuti kutilanano. Bhrukuti kutilanano. Chakarakopam shambhuscha. Brukuti kutilananau. Chakarakopam shambhuscha. Bhrukuti kutilanano. Chakarakopam shambhuscha. Bhrukuti kutilanano. Chakarakopam shambhuscha. Bhrukuti kutilanano. Tatoti kopapurnasya. Tatoti kopapurnasya. Tatoti kopapurnasya. Tatoti kopapurnasya. Chakrino vadanat tatah. Chakrino vadanat tatah. Chakrino vadanat tatah. Chakrino vadanat tatah. Nishchakrama mahattejo. Nishchakrama mahattejo. Nishchakrama mahattejo. Nishchakrama mahattejo. Brahmana shankarasya cha. Brahmana shankarasya cha. Brahmana shankarasya cha. Brahmana shankarasya cha. Okay, this completes 10 shlokas. So thank you. Anybody else? Bhuvaнаji, can you do from this? Yeah. Anyeshan chaiva devanam. Anyesham chaiva devanam. Anyesham chaiva devanam. Anyesham chaiva devanam. Chakradhinam shariratah. Chakradinam shariratah. Chakradinam shariratah. Chakradinam shariratah. Nirgatam sumahattejas. Nirgatam sumahattejas. Nirgatam sumahattejas. Nirgatam sumahattejas. Tachaikyam samagachata. Tach chaikyam samagachata. Tach chaikyam samagachata. Tach chaikyam samagachata. Nirgatam sumahattejas. Tachaikyam samagachata. Nirgatam sumahattejas. Tachaikyam samagachata. Nirgatam sumahattejas. Tachaikyam samagachata. Nirgatam sumahattejas. Tachaikyam samagachata. Ativa tejasah kootam. Ativa tejasah kootam. Ativa tejasah kootam. Ativa tejasah kootam. Jvalantamiva parvatam. Jvalantamiva parvatam. Jvalantamiva parvatam. Jvalantamiva parvatam.
ददृशुस्ते सुरास्तत्र ददृशुस्ते सुरास्तत्र ददृशुस्ते सुरास्तत्र ददृशुस्ते ददृशुस्ते सुरास्तत्र ददृशुस्ते सुरास्तत्र ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् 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 अतुलं तत्र तत्तेजस् अतुलं तत्र तत्तेजस् अतुलं तत्र तत्तेजस् अतुलं तत्र तत्तेजस् सर्वदेव शरीरजम् सर्वदेव शरीरजम् सर्वदेव शरीरजम् सर्वदेव शरीरजम् एकस्तं तदभून्नारी एकस्थं तदभून्नारी एकस्थं तदभून्नारी एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा व्याप्तलोकत्रयं त्विषा व्याप्तलोकत्रयं त्विषा व्याप्तलोकत्रयं त्विषा एकस्तं तदभून्नारी व्याप्तलोकत्रयं त्विषा एकस्तं तदभून्नारी व्याप्तलोकत्रयं त्विषा एकस्तं तदभून्नारी व्याप्तलोकत्रयं त्विषा एकस्तं तदभून्नारी व्याप्तलोकत्रयं त्विषा यदभूच्छाम्भवं तेजस् यदभूच्छाम्भवं तेजस् यदभूच्छाम्भवं तेजस् यदभूच्छाम्भवं तेजस् तेनाजायत तन्मुखम् तेनाजायत तन्मुखम् तेनाजायत तन्मुखम् तेनाजायत तन्मुखम् यदभूच्छाम्भवं तेजस्तेनाजायत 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 तन्मुखम् यां येन चाभवन् केशा यां येन चाभवन् केशा यां येन चाभवन् केशा यां येन चाभवन् केशा बाहवो विष्णुतेजसा बाहवो विष्णुतेजसा बाहवो विष्णुतेजसा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मम् सौम्येन स्तनयोर्युग्मम् सौम्येन स्तनयोर्युग्मम् सौम्येन स्तनयोर्युग्मम् मध्यं चैन्द्रेण चाभवत् मध्यं चैन्द्रेण चाभवत् मध्यं चैन्द्रेण चाभवत् मध्यं चैन्द्रेण चाभवत् सौम्येन स्तनयोर्युग्मं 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 मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्गोरु वारुणेन च जङ्गोरु वारुणेन च जङ्गोरु वारुणेन च जङ्गोरु नितम्बस्तेजसा भुवः
नितम्बस्तेजसा भुवः नितम्बस्तेजसा भुवः नितम्बस्तेजसा भुवः Once more. नितम्बस्तेजसा भुवः वारुणेन च जङ्गोरो नितम्बस्तेजसा भुवः वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ ब्रह्मणस्तेजसा पादौ ब्रह्मणस्तेजसा पादौ ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा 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 ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्यः वसूनां च कराङ्गुल्यः वसूनां च कराङ्गुल्यः वसूनां च कराङ्गुल्यः कौबेरेणे च नासिका कौबेरेण च नासिका कौबेरेण च कौबेरेण च नासिका कौबेरेण च नासिका कौबेरेण च नासिका कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूता तस्यास्तु दन्ताः सम्भूता तस्यास्तु दन्ताः सम्भूता तस्यास्तु दन्ताः सम्भूता प्राजापत्येन तेजसा प्राजापत्येन तेजसा प्राजापत्येन तेजसा प्राजापत्येन तेजसा नयनत्रितयं जज्ञे नयनत्रितयं जङ्गे नयनत्रितयं जङ्गे नयनत्रितयं जङ्गे तथा पावकतेजसा तथा पावकतेजसा तथा पावकतेजसा तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजः भ्रुवौ च सन्ध्ययोस्तेजः भ्रुवौ च सन्ध्ययोस्तेजः भ्रुवौ च सन्ध्ययोस्तेजः भ्रुवौ श्रवणा च सन्ध्ययोस्तेजः श्रवणावनिलस्य च श्रवणावनिलस्य च श्रवणावनिलस्य च श्रवणावनिलस्य च अन्येषां चैव देवानाम् अन्येषां चैव देवानाम् अन्येषां चैव देवानाम् अन्येषां चैव देवानां सम्भवस्तेजसां शिवा सम्भवस्तेजसां शिवा सम्भवस्तेजसां शिवा सम्भवस्तेजसां शिवा ततः समस्तदेवानां ततः समस्तदेवानां ततः समस्तदेवानां ततः समस्तदेवानां तेजो राशिसमुद्भवाम् तेजो राशिसमुद्भवाम् तेजो राशिसमुद्भवाम् तेजो राशिसमुद्भवाम् तां विलोक्यमुदं प्रापुर् तां विलोक्य मुदं प्रापुर्
तां विलोक्यमुदं प्रापुर् तां विलोक्यमुदं प्रापुर् अमरा महिषार्दिताः अमरा महिषार्दिताः अमरा महिषार्दिताः अमरा महिषार्दिताः ततो देवा दधुस्तस्यै ततो देवा ददुस्तस्यै ततो देवा ददुस्तस्यै ततो देवा ददुस्तस्यै स्वानि स्वान्यायुधानि च स्वानि स्वान्यायुधानि च स्वानि स्वान्यायुधानि च स्वानि स्वान्यायुधानि च this ni and swa you can hold it स्वानिस्वान्यायुधानि च स्वानि स्वान्यायुधानि च स्वानि स्वान्यायुधानि च स्वानि स्वान्यायुधानि च शूलं शूलाद्विनिष्कृष्य शूलं शूलाद् विनिष्कृष्य शूलं शूलाद् विनिष्कृष्य शूलं शूलाद् विनिष्कृष्य ददौ तस्यै पिनाकदृक् ददौ तस्यै पिनाकदृक् ददौ तस्यै पिनाकदृक् ददौ तस्यै पिनाकदृक् So since the last akshara underneath the ka you have a halantam, it is to be pronounced as pinakadrik like that. Everywhere पिनाकदृक् yeah. ओके Chakra. शूलं शूलाद् विनिष्कृष्य ददौ तस्यै पिनाकदृक् शूलं शूलाद् विनिष्कृष्य ददौ तस्यै पिनाकदृक् शूलं शूलाद् विनिष्कृष्य ददौ तस्यै पिनाकदृक् Chakran cha dattavan Krishna. चक्रं च दत्तवान् कृष्ण चक्रं च दत्तवान् कृष्ण चक्रं च दत्तवान् कृष्ण Samutpatya swachakratah. समुत्पाट्य स्वचक्रतः समुत्पाट्य स्वचक्रतः समुत्पाट्य स्वचक्रतः Shankan cha varunah shaktim. शङ्कं च वरुणः शक्तिं शङ्कं च वरुणः शक्तिं शङ्कं च वरुणः शक्तिं ददौ तस्यै हुताशनः. ददौ तस्यै हुताशनः ददौ तस्यै हुताशनः ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापम्. मारुतो दत्तवांश्चापं मारुतो दत्तवांश्चापं मारुतो दत्तवांश्चापं बाणपूर्णे तते शुदी. बाणपूर्णे तथे युधि शुदी. बाणपूर्णे तथे शुधि बाणपूर्णे तथे शुधि बाणपूर्णे तथे शुधि वज्रमिन्द्रसमुत्पाट्य. वज्रमिन्द्रसमुत्पाट्य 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 कुलिशादमराधिपः. कुलिशादमराधिपः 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 Okay, this is until 22. So thank you. Ram, can you do from 23? Sure. Okay. So there are totally 69 shlokas in second chapter. So the plan today is to go up till 35. Okay. Dadau tasyai sahasraksho. ददौ तस्यै सहस्राक्षो ददौ तस्यै सहस्राक्षो ददौ तस्यै सहस्राक्षो
घण्टामैरावतात् गजात् घण्टामैरावतात् गजात् घण्टामैरावतात् गजात् घण्टामैरावतात् गजात् This is another place where if you see underneath the jat, the ta, there will be a halant. So that is why we are pronouncing it as Ganta Mairavadat Gajate. That hence that sound comes. Jate. Like that. Moving on. Kala Dandat Yamo Dandam. कालदण्डाद्यमो दण्डम् कालदण्डाद्यमो दण्डम् कालदण्डाद्यमो दण्डम् Pasham Chambupatir पाशं चाम्बुपतिर्ददौ पाशं चाम्बुपतिर्ददौ पाशं चाम्बुपतिर्ददौ Prajapatishchakshamalam. प्रजापतिश्चाक्षमालां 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 Tadau Brahma Kamandalum. तदो ब्रह्माकमण्डलुं तदो ब्रह्माकमण्डलुं तदो ब्रह्माकमण्डलुं Samastaromakupeshu. समस्तरोमकूपेषु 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 निजरश्मीन् दिवाकरः निजरश्मीन् दिवाकरः निजरश्मीन् दिवाकरः निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गम् कालश्च दत्तवान् खड्गम् कालश्च दत्तवान् खड्गम् कालश्च दत्तवान् खड्गम् तस्यै चर्म च निर्मलम् तस्यै चर्म च निर्मलम् तस्यै चर्म च निर्मलम् तस्यै चर्म च निर्मलम् क्षीरोदश्चामलं हारम् क्षीरोदश्चामलं हारम् क्षीरोदश्चामलं हारम् क्षीरोदश्चामलं हारम् अजरे च तताम्भरे अजरे च तथाम्बरे अजरे च तथाम्बरे अजरे च तथाम्बरे चूडामणिन् तथा दिव्यम् चूडामणिं तथा दिव्यम् चूडामणिं तथा दिव्यम् चूडामणिं तथा दिव्यम् So everywhere, if you notice, I will stop in that 50% place. So you know that you need to stop there or take a breath or pause so that the sentence completes. It is like the sound comes properly. Chudamanim tatha divyam kundale katakani cha. चूडामणिं तथा दिव्यम् कुण्डले कटकानि च चूडामणिं तथा दिव्यम् कुण्डले कटकानि च चूडामणिं तथा दिव्यम् कुण्डले कटकानि च Ardhachandram tatha shubhram. अर्धचन्द्रं तथा शुभ्रम् अर्धचन्द्रं तथा शुभ्रम् अर्धचन्द्रं तथा शुभ्रम् Keyuran sarvabahushu. केयूरान् सर्वबाहुषु केयूरान् सर्वबाहुषु केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद् नूपुरौ विमलौ तद्वत् नूपुरौ विमलौ तद्वत् नूपुरौ विमलौ तद्वत् ग्रैवेयकमनुत्तमम् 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 नूपुरौ विमलौ तद्वद् ग्रैवेयकमनुत्तमम् नूपुरौ विमलौ तद्वत् ग्रैवेयकमनुत्तमम् नूपुरौ विमलौ तद्वत् ग्रैवेयकमनुत्तमम् नूपुरौ विमलौ तद्वत् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि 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 समस्तास्वङ्गुलीषु च
समस्तास्वङ्गुलीषु च समस्तास्वङ्गुलीषु च समस्तास्वङ्गुलीषु च विश्वकर्मा दधौ तस्यै विश्वकर्मा ददौ तस्यै विश्वकर्मा ददौ तस्यै विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् परशुं चाति निर्मलम् परशुं चाति निर्मलम् परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि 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 तथा भेद्यं च दंशनम् तथा भेद्यं च दंशनम् तथा भेद्यं च दंशनम् तथा भेद्यं च दंशनम् अम्लानपङ्कजां मालाम् अम्लानपङ्कजां मालाम् अम्लानपङ्कजां मालाम् अम्लानपङ्कजां मालाम् शिरस्युरसि चापराम् शिरस्युरसि चापराम् शिरस्युरसि चापराम् शिरस्युरसि चापराम् अदधज्जलधिस्तस्यै अददज्जलधिस्तस्यै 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 पङ्कजं चातिशोभनम् पङ्कजं चातिशोभनम् पङ्कजं चातिशोभनम् पङ्कजं चातिशोभनम् हिमवान् वाहनं सिंहम् हिमवान् वाहनं सिंहम् हिमवान् वाहनं सिंहम् हिमवान् वाहनं सिंहम् रत्नानि विविधानि च रत्नानि विविधानि च रत्नानि विविधानि च रत्नानि विविधानि च ददावशून्यं सुरया ददावशून्यं सुरया ददावशून्यं सुरया ददावशून्यं सुरया पानपात्रं धनाधिपः पानपात्रं धनाधिपः पानपात्रं धनाधिपः पानपात्रं धनाधिपः शेषश्च सर्वनागेशो शेषश्च सर्वनागेशो शेषश्च सर्वनागेशो शेषश्च सर्वनागेशो महामणिविभूषितम् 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 नागहारं दधौ तस्यै नागहारं ददौ तस्यै नागहारं ददौ तस्यै नागहारं ददौ तस्यै दत्ते यः पृथिवीमिमाम् धत्ते यः पृथिवीमिमाम् धत्ते यः पृथिवीमिमाम् धत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी अन्यैरपि सुरैर्देवी अन्यैरपि सुरैर्देवी अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा भूषणैरायुधैस्तदा भूषणैरायुधैस्तथा भूषणैरायुधैस्तथा सम्मानिताननादोच्छै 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 साट्टः सम्मुहुर्मुहुः साट्ठः सम्मुहुर्मुहुः साट्ठः सम्मुहुर्मुहुः साट्ठः सम्मुहुर्मुहुः तस्यानादेन घोरेण तस्यानादेन घोरेण तस्यानादेन घोरेण तस्यानादेन घोरेण कृत्स्नमापूरितन्नभः कृत्स्नमापूरितं नभः कृत्स्नमापूरितं नभः कृत्स्नमापूरितं नभः अमायतातिमहता अमायतातिमहता
अमायताति महता अमायताति महता प्रतिशब्दो महानभूत् प्रतिशब्दो महानभूत् प्रतिशब्दो महानभूत् प्रतिशब्दो महानभूत् चुक्षुभुः सकलालोका चुक्षुभुः सकलालोका चुक्षुभुः सकलालोका चुक्षुभुः सकलालोका समुद्राश्च च कंपिरे समुद्राश्च च कंपिरे समुद्राश्च च कंपिरे समुद्राश्च च कंपिरे चचालवसुधाचेलु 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 सकलाश्च महीधराः सकलाश्च महीधराः सकलाश्च महीधराः सकलाश्च महीधराः जयेति देवाश्च मुदा जयेति देवाश्च मुदा जयेति देवाश्च मुदा जयेति देवाश्च मुदा कामोचुः सिंहवाहिनीम् तामोचुः सिंहवाहिनीम् तामोचुः सिंहवाहिनीम् तामोचुः सिंहवाहिनीम्. Yeah, here you have to notice the mu is dirgham, so tamochus simhavahinim. तामोचुः Go ahead. तामोचुः सिंहवाहिनीम् तामोचुः सिंहवाहिनीम् तामोचुः सिंहवाहिनीम्. तुष्टुवुर्मुनयश्चैनाम् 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 भक्तिनम्रात्ममूर्तयः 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 दृष्ट्वा समस्तं संक्षुब्धम् दृष्ट्वा समस्तं संक्षुब्धम् दृष्ट्वा समस्तं संक्षुब्धम् दृष्ट्वा समस्तं संक्षुब्धम् त्रैलोक्यममरारयः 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 सन्नद्धाखिलसैन्यास्ते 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 समुत्थस्थु रुधायुधाः समुत्तस्थुरुदायुधाः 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 आकिमेततिति क्रोधात् आह किमेतद् आह किमेतद्. iti क्रोधात्. There are three words. Okay. Akimetat iti क्रोधात्. So akimedat iti क्रोधात्. Akimedat iti क्रोधात्. आकिमेतति आकिमेत इति क्रोधा So that आकिमेदत् have a visarga. So it has to be akimedat iti क्रोधात्. आकिमेदत् इति क्रोधा आकिमेदत् इति क्रोधा आकिमेदत् इति क्रोधा. No, don't stop till krodha. Go till krodhat. So क्रोधात् akimedat iti क्रोधात्. आकिमेतदिति क्रोधात् आकिमेतदिति क्रोधात् आकिमेतदिति क्रोधात्. आभाष्य महिषासुरः आभाष्य महिषासुरः आभाष्य महिषासुरः आभाष्य महिषासुरः. आखिमेददिति क्रोधादाभाष्य महिषासुरः आकिमेतदिति क्रोधात् आभाष्य महिषासुरः आकिमेतदिति क्रोधात् आभाष्य महिषासुरः आकिमेतदिति क्रोधात् आभाष्य महिषासुरः. अभ्यधावत तं शब्दम् अभ्यधावत तं शब्दम्
अभ्यधावत तं शब्दम् अभ्यधावत तं शब्दम् अशेषैरसुरैर्वृतः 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 अशेषैरसुरैर्वृतः. Okay, I think we'll do one more shloka. Sadada. Here, the point you have to notice, sa and dadarsha is there, right? You should not read it as separate words. You should not sa dadarsha. You should not read like that. You should read it as sadadharisha tatho devi. Sa and the put it together. So sadadharisha tatho devi. तददर्शततो देवीं तददर्शततो देवीं तददर्शततो देवीं व्याप्तलोकत्रयां त्विषा व्याप्तलोकत्रयां त्विषा व्याप्तलोकत्रयां त्विषा व्याप्तलोकत्रयां त्विषा पादाक्रान्त्यानतभुवम् पादाक्रान्त्या नतभुवम् पादाक्रान्त्या नतभुवम् पादाक्रान्त्या नतभुवम् किरीटोल्लिखिताम्बराम् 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 किरीटोल्लिखिताम्बराम्. Okay, we will stop till here. We have completed 38 shlokas. So in the next class, we will complete the second chapter fully. Let me stop.